नमो नमो बंधवः। विगते पाठे अनुदात्त धातूनां संग्रहकारिकाः अस्माभिः पठिताः। अजन्तेषु षट्कानां धातूनां संग्रहः कृतः। तद्भिन्नाः सर्वे अजन्ताः अनिट्काः सन्ति। हलन्तेषु अनुदात्तानाम् अर्थात् अनिट्कानां धातूनां संग्रहः कृतः। परिगणित भिन्नाः सर्वेपि धातवः षट्काः सन्ति इति अस्माभिः ज्ञातव्यं स्मर्तव्यम्। अतएव भूधातुः ऊदन्तत्वात् षट् वर्तते, यतो हि सर्वेपि ऊदन्ताः धातवः षटः सन्ति। एध धातुः षट् वर्तते, यतो हि संग्रहकारिकासु धकारान्तेषु येषां धातूनां परिगणनं कृतं विद्यते तेषु अयं नायाति। के धातवः सन्ति धकारान्ताः अनुदात्ताः? क्रोध क्षुधि बुध्यति, बन्धिर् युधि रुधि राधि व्यध शुधः साधि सिद्ध्यति। एते कति सन्ति? एकादश। धान्तेषु एकादश धातवः अनुदात्ताः सन्ति। तेषु एद धातुः नास्ति, अतः अयं धातुः षट् वर्तते। अतएव लुटि एधिता लृटि एधिष्यते। आशीर्लिंगि एधिशिष्ट, लुङि ऐधिष्ट, लृङि ऐधिष्यत इत्यादिषु प्रयोगेषु सर्वत्र इडागमो भवति। अग्रे तृतीयः धातुरस्ति स्पर्ध संघर्षे। संघर्षे अर्थे अयं स्पर्ध धातुः वर्तते। अन्त्यः अकारः अनुदात्तः इत्संज्ञकः, इत्वात् तस्य लोपो भवति। अतः एधवत् अयमपि धकारान्तः अस्ति। एधवच्च अयमपि षट् वर्तते। परिगणितेषु धकारान्तेषु अयमपि नायाति। अनुदात्तेत्वात् आत्मनेपदी अस्ति। उक्तमेव पूर्वं कथन्ताः षट्त्रिंशत् अनुदात्तेतः सन्ति। अतः ते सर्वे कत्थपर्यन्ताः धातवः आत्मनेपदिनः सन्ति। स्पर्ध धातोः अर्थः अस्ति संघर्षः। संघर्षो नाम पराभिभवेच्छा। परान् शत्रून् अभिभवितुं या इच्छा, सा पराभिभवेच्छा। पराभिभव विषयिणी इच्छा, पराभिभव कर्मिका इच्छा। अभिभवो नाम पराजयः। परान् शत्रून् पराजेतुं या इच्छा सा पराभिभवेच्छा, सैव संघर्षः। परान् पराजेतुं संघर्षो भवति पक्ष प्रतिपक्षयोर्मध्ये। तर्हि संघर्षे अर्थे अयं स्पर्ध धातुः वर्तते। अस्य धातोः सकर्मका कर्मकत्व विषये मत भिन्नता दृश्यते। केचिद् वदन्ति यत् अयम् अकर्मकः, केचिद् वदन्ति यत् अयं सकर्मकः। धातवः द्विविधाः सन्ति, सकर्मकाः अकर्मकाश्च इति जानीमो वयम्। येषां धातूनां धात्वर्थ क्रियाणां कर्म भवति स धातुः
अथवा ते धातवः सकर्मकाः। येषां धातूनां कर्म न भवति ते अकर्मकाः भवन्ति। किम अयं स्पर्धधातुः सकर्मकः उत अकर्मकः इति विचारणायां क्रियमाणायां दृश्यते यत् प्रयोगो भवति देवदत्तो यज्ञदत्तं स्पर्धयति। ण्यन्त पद घटितम् इदं वाक्यं। तत्र पूर्ववाक्यं भवति अण्यन्त पद घटितम्। अण्यन्तात् धातोः लकारे तिवादौ आदेशे यत् तिङन्तं पदं भवति तदेव उच्यते अण्यन्त पदेन। अण्यन्तं तु पदं न भवति, अण्यन्तात् धातोः तिङि तिङन्तं पदं भवति। अण्यन्त प्रयोगे वाक्यं भवति यज्ञदत्तः स्पर्धते। अत्र स्पर्धातुः अण्यन्तः अस्ति, औपदेशिकः अस्ति। स्पर्धशङ्कर्ते अस्य लटि प्रथमैकवचने प्रथम पुरुषैकवचने रूपम् अस्ति स्पर्धते। यज्ञदत्तः स्पर्धते। अतं यज्ञदत्तं स्पर्धितुं प्रेरयति। तस्य प्रेरकः कश्चन अस्ति देवदत्तः। इति देवदत्तः यज्ञदत्तं स्पर्धयति। एतादृशः अण्यन्त घटित प्रयोगो भवति। अण्यन्त घटितः प्रयोगः अस्ति देवदत्तः स्पर्धति। अण्यन्त घटितः प्रयोगः अस्ति देवदत्तः यज्ञदत्तं स्पर्धयति। अस्मिन् वाक्ये यज्ञदत्तस्य कर्मसंज्ञा विहिता। यः यज्ञदत्तः अण्यन्त प्रयोगस्य कर्ता अस्ति, तस्य कर्तुः कर्मसंज्ञा विहिता अण्यन्त प्रयोगे। केन सूत्रेण? गति बुद्धि प्रत्यवसानार्थ शब्द कर्मा कर्मकाणा मणि कर्ता स लौ। अण्यन्तस्य यः कर्ता तस्य अण्यन्तावस्थायां कर्मसंज्ञा भवति। केषां धातूनां प्रयोगे? गत्यर्थानां बुद्ध्यर्थानां प्रत्यवसानार्थानां शब्द कर्मकाणां अकर्मकाणां च धातूनां प्रयोगे। अत्र यस्य धातोः प्रयोगः अस्ति स्पर्ध धातोः, सः गत्यर्थको नास्ति, बुद्ध्यर्थको नास्ति, प्रत्यवसानार्थकोऽपि नास्ति, शब्द कर्मकोऽपि नास्ति। तर्हि कीदृशः अस्ति? अकर्मकः। अकर्मकः अस्ति। अतएव अकर्मकस्य स्पर्ध धातोः प्रयोगे अण्यन्तस्य स्पर्ध धातोः यः कर्ता यज्ञदत्तः तस्य अण्यन्त प्रयोगे कर्मसंज्ञा भवति। कर्मसंज्ञायां सत्यां कर्मणि द्वितीया भवति। अन्यथा अनुक्ते कर्तरि तृतीया स्यात्। कर्मसंज्ञायां यज्ञदत्तम् इति प्रयोगः जातः। तेन किम् आयातम्? यद् अयं स्पर्ध धातुः अकर्मकः वर्तते। किन्तु कौमुद्याम् एव आत्मनेपद प्रक्रियायां स्पर्धायाम् अङ्गः इति सूत्रं वर्तते। किं भवति? एतेन सूत्रेण आङ् पूर्वकात् वेय धातोः स्पर्धायाम् अर्थे, अस्य धातुः यः अर्थः स्पर्ध धातोः अर्थः स्पर्धा, स्पर्धायाम् अर्थे किं भवति? नित्यम् आत्मनेपदं भवति।
तस्य उदाहरणं किं दत्तम् अस्ति? अस्यां कौमुद्याम् एव उदाहरणम् अस्ति। कृष्णः चाणूरम् आह्वयते। आङ्पूर्वकः हुए धातुः स्पर्धार्थकः अस्ति, अतः तस्मात् धातोः स्पर्धायाम् अर्थे आत्मने पदम् एव भवति। आह्वयते। अत्र आह्वयते इति क्रियापदस्य कर्म अस्ति। चाणूरम् इति कर्मणि द्वितीया अस्ति। एतेन प्रयोगेण किं ज्ञातम्? यत् अयं धातुः सकर्मकः अस्ति। आह्वयते स्पर्धार्थकः अस्ति। हुए धातुः स्पर्धार्थस्य वाचकः यः धातुः सः सकर्मकः। यथा आङ्पूर्वकः हुए धातुः तथैव स्पर्ध धातुः। समानार्थौ एतौ द्वौ धातु स्तः। स्पर्धार्थः स्पर्ध धातोः अपि अस्ति, आङ्पूर्वकस्य हुए धातोः अपि अस्ति। यथा आङ्पूर्वकः हुए धातुः स्पर्धायाम् अर्थे सकर्मकः, तथैव अयं स्पर्ध धातुः अपि तस्मिन्नेव अर्थे सकर्मकः एव स्यात्। परन्तु देवदत्तो यज्ञदत्तं स्पर्धयति इत्यत्र तु अकर्मकः अस्ति। तर्हि किम् अस्माभिः मंतव्यं? किम् अयं धातुः सकर्मकः अथवा अकर्मकः? अस्याः शङ्कायाः समाधानाय ग्रन्थकृता उच्यते। धात्वर्थे नोपसंग्रहात् अकर्मकः। अयं धातुः अकर्मकः अस्ति। कथम् अस्ति अकर्मकः? यतो हि अस्य धातोः यः अर्थः, कः अर्थः? पराभिभवेच्छा। तत्र धात्वर्थे एव कर्म संगृहीतम् अस्ति। परान् अभिभवेच्छा, परान् अभिभवितुम् इच्छा इत्यत्र कर्म वर्तते परान् इति। सः धात्वर्थान्तर गतमेव विद्यते। यत् कर्म विद्यते तत् धात्वर्थान्तर्गतं विद्यते। येषां धातूनाम् अर्थे एव कर्म निहितं भवति, स धातुः अकर्मकः इत्युच्यते। कथं कथं कदा कदा के धातवः अकर्मकाः भवन्ति इति व्यवस्थार्थम् एका कारिका अस्ति। स्मरन्ति भवन्तः तां कारिकां? नहीं वक्तव्यं? नहीं, तो प्रसिद्धिरस्ति। कदा कदा धातवः केषु केषु अर्थेषु भवन्ति अकर्मकाः इति संगृह्यते। धातोरर्थान्तरे वृत्तेर् धात्वर्थे नोपसंग्रहात् प्रसिद्धेरविवक्षातः कर्मणो कर्मिका क्रिया। क्रिया अकर्मिका भवति। कस्यां कस्यां स्थितौ? तो प्रथमा स्थितिः अस्ति धातोः अर्थान्तरे वृत्तेः। एक एव धातुः कस्मिंश्चित् अर्थे सकर्मकः भवति, स एव धातुः अन्यस्मिन् अर्थे अकर्मकोऽपि भवति। यतोहि उक्तमेव प्राक् धातवः अनेकार्थाः सन्ति। उपसर्गाः तेषां तेषाम् अर्थानां द्योतकाः भवन्ति। वस्तुतः ते सर्वेपि अर्थाः धातोः एव भवन्ति। उपसर्गाणाम् अर्थाः न भवन्ति, ते तु द्योतकाः। यथा भूधातुः सत्तार्थकः अस्ति, तस्य धातोः अन्यानि अपि बहूनि अर्थरूपाणि सन्ति। अनुपूर्वकस्य भूधातोः अनुभवः अर्थः, परिपूर्वकस्य तस्य धातोः परिभवः अर्थः, अनादरः।
संपूर्वकस्य संभवः अर्थः उद्पूर्वकस्य उद्भवः अर्थः अनेके अर्थाः सन्ति ते सर्वे अर्थाः तस्यैव धातोः सन्ति स्वभू धातुः यदा सत्तायाम् अर्थे भवति तदा अकर्मको भवति यदा स एव धातुः अनुभवे अर्थे भवति तदा सकर्मको भवति सुखम अनुभवति दुःखम अनुभवति देवदत्तः धातोः अर्थान्तरे अन्यस्मिन् अर्थे वृत्तेः वर्तनात् सः सकर्मकः अपि धातुः अन्यस्मिन् अर्थे अकर्मको भवति धातोरर्थान्तरे वृत्तेः अन्या स्थितिः अस्ति धात्वर्थेनोपसंग्रहात् सैव स्थितिः अत्र उक्ता वर्तते धात्वर्थेन कर्मणः यत्र संग्रहः भवति अंतर्भावो भवति धात्वर्थे एव कर्मणः यत्र अंतर्भावः अस्ति तत्र स धातुः तस्य धातोः अर्थः या क्रिया सा क्रिया अकर्मिका उच्यते अत्र सैव स्थितिः वर्तते स्पर्ध धातोः अर्थः संघर्षः संघर्षो नाम पराभिभवेच्छा अस्मिन् अर्थे एव कर्म संगृहीतम् अस्ति पर इति कर्म विद्यते तस्य संग्रहः अर्थे विद्यते अतः धात्वर्थेन पराभिभवेच्छा रूपेण कर्मणः पर इत्यस्य संग्रहात् अंतर्भावात् अयं धातुः अकर्मकः अस्ति अतएव देवदत्तो यज्ञदत्तं स्पर्धयति इत्यत्र स्पर्ध धातोः अकर्मकत्वात् तस्य अन्यन्तावस्थायाः कर्तुः यज्ञदत्तस्य ण्यन्तावस्थायां कर्म संज्ञा जाता कर्म संज्ञायां सत्यां द्वितीया अस्ति तत्तु समाहितम् परन्तु तस्य समाधानं किम् कृष्णः चाणूरम् आह्वयते तत्र तु सकर्मकता दृश्यते तदर्थं वक्तव्यं यत् यदा अविभव पूर्वकम् आह्वानम् अस्य धातोः अर्थः स्वीक्रियते आचार्यैः कः अर्थः अविभव पूर्वकम् आह्वानम् तदा धात्वर्थे कर्मणः संग्रहो न भवति अतएव तादृश्यां स्थितौ अयं धातुः सकर्मको भवति एवं च अर्थभेदेन यदा परिभवेच्छा इत्यर्थः तदा धात्वर्थे कर्मणः संग्रहात् अकर्मकः यदा अविभव पूर्वकम् आह्वानम् अर्थः तदा कर्मणः असंग्रहात् अयं धातुः सकर्मकोऽपि भवितुम् अर्हति इत्येषा व्यवस्था अत्र पराभिभवेच्छा इति अर्थः दर्शितः अतः अस्मिन् अर्थे धात्वर्थेन धात्वर्थः या क्रिया का क्रिया पराभिभवेच्छा तस्यां क्रियायां कर्मणः पर इत्यस्य संग्रहात् अयं धातुः अकर्मकः भवतु नाम धात्वर्थ विषये चर्चा जाता इदानीं रूपाणि वक्तव्यानि लटि लकारे एद धातुवत् एव रूपाणि सैव प्रक्रिया किंचित नवीनं विशिष्टं कार्यम् अत्र नास्ति स्पर्ध धातोः वर्तमाने अर्थे लटि लटः स्थाने आत्मने पद संज्ञकेषु तादिषु आदेशेषु कृतेषु तेषां प्रत्ययानां सार्वधातुकत्वात् कर्तरि शप् इति शपि विकरणे अनुबंध लोपे स्पर्ध अ त प्रत्ययस्य टेः एत्वे स्पर्धते इति रूपम् द्विवचने प्रथम पुरुष द्विवचने अपि मध्यम पुरुष द्विवचने अपि आताम इत्यस्य आथाम इत्यस्य आदि आकारः तस्य आतोङ्गितः इत्यनेन इ आदेशो भवति यकार लोपो भवति अकारस्य इकारस्य च उभयोः स्थाने गुणो भवति टेः त्वं भवति अतः रूपं भवति स्पर्धेते प्रथम पुरुष द्विवचने
बहुवचने झस्य अन्तादेशे शपः अकारस्य अन्तस्य च अकारस्य उभयोः अकारयोः स्थाने अतो गुणे इति पररूपे अकारादेशे स्पर्धन्ते। मध्यम पुरुष पुरुषैक वचने था सहसे इत्यादेशे स्पर्धा से। द्विवचने स्पर्धे थे। बहुवचने स्पर्धद्वे अमहेत्वे। उत्तम पुरुषैक वचने इटः इकारस्य एत्वे स्पर्ध ए अतो गुणे इति पररूपे स्पर्धे। द्विवचने बहुवचने वहे महे इकारस्य एत्वे तस्मिन् परे पूर्वस्य स्पर्ध इति अदन्तस्य अंगस्य अतो दीर्घो ययि इति दीर्घादेशे स्पर्धावहे स्पर्धामहे। एवं च लटि रूपाणि सन्ति। स्पर्धते स्पर्धेते स्पर्धन्ते स्पर्धसे स्पर्धेते स्पर्धत्वे स्पर्धे स्पर्धावहे स्पर्धामहे। अग्रे लिटि स्पर्ध धातुः लिटि लकारे एत धातुस्तु इजादि अस्ति अतः तत्र आम भवति। आमन्तात् क्रीलिट इत्यादीनाम् अनुप्रयोगो भवति। अयं धातुः इजादिः नास्ति अत्र आम नास्ति। स्पर्ध धातुः लिटि लिटः स्थाने तादि प्रत्ययादेशे प्रथम पुरुषैक वचने तादेशे स्पर्ध त प्रत्ययस्य लिट् च इति सूत्रेण आर्धातुक संज्ञा अस्ति। अतः आर्धातुकत्वात् सार्वधातुक संज्ञायाः बाधात् शप न भवति। तस्य स्थाने एष इति आदेशो भवति। लिटस्तजयोरेषिरेच तत्र शकारस्य इति संज्ञा लोपो भवति। किं जातं रूपं स्पर्ध ए धातोः लिटि धातोरनभ्यासस्य एकाचो द्वे प्रथमस्य इति प्रथमस्य एकाचः स्पर्ध इत्यत्र एकः एव एकाच व्यपदेशिबद्ध भावेन स एव प्रथमः एकाच तस्य द्वित्वं भवति। स्पर्ध इत्यस्य द्वित्वे कृते स्पर्ध स्पर्ध ए इति रूपं जातम्। पूर्वस्य स्पर्ध इत्यस्य अभ्यास संज्ञा भवति। केन सूत्रेण पूर्वोऽभ्यासः। अभ्यासे हलादिः शेषो भवति। केन सूत्रेण हलादिः शेषः इत्यनेन। तेन अत्र आदिः हल्कः सकारः तस्य शेषः प्राप्तः। अन्येषां हलां पकार रेफ धकाराणां लोपः प्राप्तः। किन्तु तं हलादिः शेषम् इति सूत्रं बाधित्वा अत्र सकार लोपार्थं पकार शेषार्थं सूत्रमस्ति शरपूर्वाः खयः। सूत्रस्य अर्थः अस्ति अभ्यासस्य शरपूर्वाः खयः शिष्यन्ते। अभ्यासस्य इति पदम् अनुवृत्तम् अस्ति। कस्मात् अत्र लोपोऽभ्यासस्य इति सूत्रात्। एवं शिष्यन्ते इति अर्थः अस्ति शेषः इति पदस्य। हलादिः शेषः इति सूत्रात् शेषः इति पदम् अनुवृत्तम्। शेषः इत्यत्र कर्मणि गए शिष्यते इति शेषः। तस्य च बहुवचनान्ततया विपरिणामः कर्तव्यः। यतो हि अत्र खयः इति बहुवचनान्तं पदं वर्तते। अतः शेषः इत्यस्य बहुवचनान्ततया विपरिणामे कृते शिष्यन्ते इति अर्थः संजातः। के शिष्यन्ते शरपूर्वाः खयः। खयः शिष्यन्ते। कीदृशाः खयः ये शरपूर्वाः सन्ति। शर पूर्वः येभ्यः इति बहुव्रीहि वर्तते। शर पूर्वः येभ्यः ते शरपूर्वाः। शर इति प्रत्याहारेण तालव्य शकार मूर्धन्य शकार दन्त्य शकार एतेषां त्रयाणां वर्णानां ग्रहणं भवति। ते पूर्वतया वर्तमानाः सन्ति। येषां तादृशाः ये खयः। खय शब्देन वर्ग प्रथम द्वितीयाः सर्वे वर्णाः गृह्यन्ते।
अभ्यासे वर्ग प्रथमाः वर्ग द्वितीयाः ये वर्णाः तेभ्यः पूर्वं यदि शर्वर्णः वर्तते तर्हि हलादिः शेषः इति सूत्रेण आदिभूतस्य हलः अर्थात शरः लोपो न भवति, अपितु शरः परे ये खयः तेषां खयाम एव लोपो भवति, तेषां शेषो भवति, लोपो नहीं शेषः, खयाम शेषो भवति अर्थात खयः शिष्यन्ते अन्ये ये हलः ते सर्वे लुप्यन्ते तेन शरः अपि लोपो भवति। अत्र स्पर्ध धातौ शर वर्तते सकारः, तत्पूर्वकः खय अस्ति पकारः पवर्ग प्रथमः, अतः शर पूर्वकत्वात् पकारस्य शेषः अन्येषां हलाम आदेः सकारस्य मध्यवर्तिनः रेफस्य अन्त्यस्य धकारस्य च एतेषां त्रयाणां हलां लोपो भवति। प इति अवशिष्यते अभ्यासे, तर्हि रूपं जातं पस्पर्ध, अग्रे ए सम्मेलने पस्पर्धे इति रूपम्। एवं सर्वेषु पुरुषेषु सर्वेषु वचनेषु धातोः द्वित्वे कृते अभ्यास कार्येषु जातेषु पस्पर्ध इति रूपं समानं भवति। तत्र प्रत्ययाः योजनीयाः। प्रथम पुरुषैक वचने तस्य एष आदेशे पस्पर्ध ए सम्मेलने पस्पर्धे, द्विवचने आताम प्रत्ययः अस्ति पस्पर्ध आताम, आताम इत्यस्य टेः आम इत्यस्य एत्वे वर्ण सम्मेलने पस्पर्धाते। बहुवचने झस्य स्थाने लिटस्तझयो रेशिरेच इत्यनेन इरेच इत्यादेशे चकारस्य इत संज्ञायां लोपे पस्पर्ध इरे सम्मेलने पस्पर्धिरे। मध्यम पुरुषैक वचने थासः स्थाने थासः से इति से इत्यादेशे पस्पर्ध से इति बलादिः अस्ति, आर्धातुक संज्ञकः अस्ति लीलादेशत्वात्, अतः तस्य इडागमो भवति। आर्धातुकस्य इड् बलादेः इत्यनेन इडागमे कृते इटः परस्य से इति प्रत्ययस्य अवयवः यः सकारः तस्य मूर्धन्यादेशो भवति आदेश प्रत्यययोः इत्यनेन, तर्हि रूपं जातं पस्पर्धिषे। द्विवचने आथामः टेः एत्वे पस्पर्धाथे, बहुवचने ध्वमः टेः एत्वे पस्पर्ध द्वे, अतस्य इडागमे पस्पर्धिद्वे। उत्तम पुरुषैक वचने इति पस्पर्ध इ इकारस्य स्थाने एत्वे एकारादेशे सम्मेलने पस्पर्धे। द्विवचने बहुवचने च वहिः महिः बलादिः अस्ति, तस्य इडागमो भवति, इडागमानन्तरं रूपं जायते पस्पर्धि वहे पस्पर्धि महे। एवं च लिटि रूपाणि जातानि पस्पर्धे पस्पर्धाते पस्पर्धिरे पस्पर्धिषे पस्पर्धाथे पस्पर्धित्वे पस्पर्धे पस्पर्धिवहे पस्पर्धिमहे। लुटि एतवत् एव रूपाणि स्पर्धातोः लुटि लुटः स्थाने प्रथम पुरुषैक वचने तादेशे तस्य सार्वधातुक संज्ञायां शपि प्राप्ते शपं बाधित्वा लुटि स्यतासिल लुटोः इत्यनेन तास् प्रत्ययो भवति, तस्य बलादित्वात् इडागमो भवति, इडागमे कृते रूपं जातं स्पर्धितास्। स्पर्धितास् इति रूपं सर्वेषु प्रत्ययेषु योजनीयम्। पूर्व रूपं भवति स्पर्धितास्, तत्र प्रत्यय योजनायां प्रत्यय प्रयुक्तानि अन्यानि कार्याणि भवन्ति। यथा तस् प्रत्ययस्य स्थाने लुटः प्रथमस्य दारुरसः इत्यनेन डा इति आदेशो भवति, डकारस्य इत संज्ञा अस्ति, लोपो भवति, आ इति अवशिष्यते, प्रत्ययस्य डित्वात् डित्व सामर्थ्यात् भवसंज्ञायाः अभावे अपि तासः टेः आस इत्यस्य लोपो भवति, लोपे कृते स्पर्धित आ इति रूपम् अस्ति। स्पर्धित इति
लघुपदम अंगम भवति तस्य उगंत लघुपदस्य च इति गुणः प्राप्तो भवति तस्य निषेधः कर्तव्यः केन दीधि वेवीटाम इति सूत्रेण यतो हि इकारः इट वर्तते अतः तस्य इटः इकारस्य गुणनिषेधे स्पर्धितः सम्मेलने स्पर्धितः द्विवचने आतां प्रत्ययस्य स्थाने रौ इति आदेशो भवति स्पर्धितास् रौ सकारस्य लोपो भवति रीच इति सूत्रेण स्पर्धिता रौ इति रूपं बहुवचने झस्य स्थाने रस इति आदेशो भवति स्पर्धितास् रस अत्रापि तासः सकारस्य रीच इत्यनेन लोपः स्पर्धितारस् ऋत्वे विसर्गे स्पर्धितारः मध्यम पुरुषैक वचने थासः स्थाने से इति आदेशो भवति स्पर्धितास् से तासः सकारस्य लोपः ताशस्त्योर लोपः इति सूत्रेण सकार लोपे कृते रूपं जातं स्पर्धितासे द्विवचने आथामि टेह एत्वे स्पर्धितासाथे बहुवचने ध्वमि टेह एत्वे स्पर्धितास् द्वे सकारस्य धीच इति सूत्रेण लोपः स्पर्धिताद्वे उत्तम पुरुषैक वचने इति इटः इकारस्य एत्वे स्पर्धितास् ए ह एति इति सूत्रेण तासः सकारस्य स्थाने हकारादेशे स्पर्धिता हे इति रूपं वही महि प्रत्यये परे प्रत्ययस्य टेः एत्वे सम्मेलने स्पर्धितास् वहे स्पर्धितास् महे इति रूपं सिद्ध्यति एवं च लुटि स्पर्धिता स्पर्धितारौ स्पर्धितारः स्पर्धितासे स्पर्धितासाथे स्पर्धिताद्वे स्पर्धिताहे स्पर्धितास्महे स्पर्धितास्महे इति रूपाणि भवन्ति एवं लिटि लकारे अपि एद् बत एव रूपाणि भवन्ति सैव प्रक्रिया स्पर्धातोः लिटि लकारे लिटः स्थाने तादि प्रत्ययाः आदेशाः भवन्ति तेषां तादीनां सार्वधातुकत्वात् शप् प्रत्ययः प्राप्तो भवति तं शपं बाधित्वा लिटि स्यतासि लिदुटोः इति सूत्रेण स्यः प्रत्ययो भवति तस्य बलादित्वात् इडागमो भवति इडागमे कृते स्पर्ध ईस्य इति रूपं इणः परस्य स्य प्रत्ययावयवस्य सकारस्य आदेश प्रत्ययो इति मूर्धन्यादेशे स्पर्धिष्य स्पर्धिष्य इति रूपं समानं सर्वेषु प्रत्ययेषु तत्र प्रत्ययाः योजनीयाः स्पर्धिष्य त टेः एत्वे स्पर्धिष्यते स्पर्धिष्य आताम् आताम् इति आकारस्य आतोनितः इति आदेशः यकारस्य लोपो व्योर्बलि इति लोपः अकारस्य इकारस्य च स्थाने गुणः एकारः टेः एत्वं तर्हि रूपं भवति स्पर्धिष्येते बहुवचने झस्य अन्तादेशे अकारयोः पररूपे स्पर्धिष्यन्ते मध्यम पुरुषैक वचने थासः से स्पर्धिष्यसे द्विवचने स्पर्धिष्य आथे टेः त्वे कृते तथैव आकारस्य इ आदेशे अकार लोपे गुणे स्पर्धिष्येथे बहुवचने ध्वमः टेः त्वे स्पर्धिष्यध्वे उत्तम पुरुषैक वचने इटः इकारस्य एत्वे स्पर्धिष्य ए अतो गुणे पररूपे स्पर्धिष्ये द्विवचने बहेः बहुवचने महेः इकारस्य एत्वे तस्मिन् परे पूर्वस्य आकारस्य दीर्घे स्पर्धिष्यामहे स्पर्धिष्यामहे एवं च लिटि रूपाणि सिद्ध्यन्ति स्पर्धिष्यते स्पर्धिष्येते स्पर्धिष्यन्ते स्पर्धिष्यसे स्पर्धिष्येथे स्पर्धिष्यन्त्वे स्पर्धिष्ये स्पर्धिष्यामहे स्पर्धिष्यामहे समयः सञ्जातः भवतु अत्रैव विरामो विधेयः अग्रिमेषु
अन्येषु लकारेषु अवशिष्टानि रूपाणि श्वः वक्ष्यन्ते। ओम शांति शांति शांति।